नमस्तस्मै गणेशाय यत्कण्ठपुष्करायते मुदा भोगघनध्वानो नीलकण्ठस्य ताण्डवे। सर्वेभ्यो नमो नमः। अहमस्मि आदित्य भोये। अहम केन्द्रीय संस्कृत विश्वविद्यालयस्य जम्बूस्य श्री रणवीर परिसरस्य शिक्षाशास्त्री विद्याशाखायाः प्रथम सत्रार्धस्य छात्राध्यापकः अस्मि। मम अनुक्रमाङ्क द्वितीय अस्ति। मम मार्गदर्शक डॉक्टर विवेक कुमार गोस्वामी महोदय अधिगम विकासयोः मनोविज्ञानमिति नाम्ना द्वितीय पत्रस्य चतुर्थ अन्यतेः बुद्धिः सम्प्रत्ययः प्रकाराश्च बुद्धिः सिद्धान्त इति अंशोपरि किञ्चित् वदामि। बुद्धिः प्रकृति सम्बन्धे वर्णनं तादृशमेव काठिन्यं यथा विद्युत् सम्बन्धे अवगमनं। वयं सर्वे विद्युत् शब्दाया विषये परिचिताः, तस्य उत्पादनं मापनं च कुर्मः, परञ्च तस्य प्रकृति विषये अवगमनं समर्थाः भवामः। इयमेव स्थितिः बुद्धेः अपि वर्तते। विद्युदेव बुद्धिः एका शक्तिः अस्ति, यस्याः विषये वयं कार्येण जानीमः। यथा गणितादि प्रश्नानां समाधानं, भवन निर्माणं, सम्यक् भाषणं, गायनम् इत्यादयः। वैयक्तिक भिन्नतामपि बुद्धि प्रधान कारणम् अस्ति। बुद्धिभेदेन प्राणिनः शिक्षा सन्ति इति सर्वविदितमेव। बुद्धि विषये चतुर्दश मनोवैज्ञानिकाः भिन्न भिन्न रूपेण स्वकीयं मतं प्रतिपादितवन्तः। केचन अनुकूलनस्य प्रकृतिः, केचन अधिगमस्य योग्यता बुद्धिः इति। फ्रीमेन महोदयस्य मतानुसारं सर्वासां परिभाषाणां विश्लेषणं कृत्वा त्रिषु भागेषु विभाजनं कृतं। प्रथमतया समायोजनस्य योग्यता बुद्धिः, द्वितीयम् अधिगमस्य योग्यता बुद्धिः, तृतीये अमूर्तचिन्तनस्य योग्यता बुद्धिः। केचन विदुषां बुद्धिविषयिणी परिभाषा दत्तं। यथा स्टर्न महोदयः बुद्धिजीवनस्य नूतन परिस्थितिः तस्य समसामयानुरूपं समायोजनस्य सामान्य योग्यता भवति। टर्मन महोदयस्य मतानुसारं व्यक्तिः तावदेव बुद्धिमान् भवति यावत् तस्मिन् अमूर्तचिन्तनस्य योग्यता भवति। बेकिधम महोदयस्य मतानुसारं अधिगम योग्यता बुद्धिः। अनन्तरं बुद्धिः सिद्धान्त। बुद्धिः सिद्धान्तस्य तात्पर्यं बुद्धिः प्रकृति संरचनयोः क्रमबद्धः स्पष्टीकरणेन च वर्तते। बहवः मनोवैज्ञानिकाः बुद्धिः संस्थान प्रकृतयोः ज्ञानार्थं बहुधा विश्लेषणात्मकम् अध्ययनं कृतवन्तः। तेषाम् उद्देश्यं बुद्धेः कारणात् तत्त्वानाञ्च ज्ञानम् आसीत्, येन बुद्धिः जटिला प्रक्रियाया ज्ञानं सम्यक् रूपेण भवेत्। बुद्धिः प्रमुख कारकीय सिद्धान्त वर्तते। यथा प्रथमतया वर्तते एककारक सिद्धान्त। अस्य सिद्धान्तस्य प्रतिपादकः तथा इतरे विद्वांसः सन्ति, यथा अल्फ्रेड बिने महोदयः, लुईस् स्टर्न महोदयः, विलियम स्टर्न। अनन्तरं द्वितीय भवति द्विकारक सिद्धान्त, स्पियरमैन महोदयः। तृतीय बहुकारक सिद्धान्त, स्थर्न महोदय। चतुर्थ समूहकारक सिद्धान्त, केली महोदय। पंचम पदानुक्रमित सिद्धान्तः। षष्ठ बुद्धि संरचना सिद्धान्त। सप्त बहुबुद्धि संरचना सिद्धान्तः, थॉर्नडाइक महोदयः। अनन्तरं भवति बुद्धिमापनं। वस्तुतः बुद्धिः तु भौतिक वस्तु नास्ति, अतः यस्याः मापनाय विशिष्टा काचित् प्रक्रिया स्यात् यत्र नास्ति संशयः। यस्या एव प्रक्रियायाः अन्वेषणं क्रमे सर्वादौ अल्फ्रेड बिने महोदय 1905 तमे वर्षे बुद्धेः परीक्षणं प्रथमवारं कृतं, यत्र तस्य सहायकरूपेण थियोडोर सिमेनोव महोदयः आसीत्। अतः परे 1908 तमे वर्षे पुनः अल्फ्रेड बिने महोदयः मानसिकयोः सम्प्रत्ययः दत्तवान्। पुनः 1912 तमे वर्षे बुद्धिलब्धे सम्प्रत्यय विलियम स्टर्न महोदय दत्तवान्, तथा 1960 तमे वर्षे बुद्धिलब्धेः सूत्रं लुईस् स्टर्न महोदयः प्रदत्तम्। एवं रूपेण बुद्धिमापनं क्रमित विकास अभवत्। अन्तिमे IQ फॉर्मूला = MA/CA × 100। धन्यवादः।